श्रीषण्मुख षट्कम् गिरितनयासुतगाङ्गपयोदितगन्धसुवासितबालतनु गुणगणभूषणकोमलभाषणक्रौञ्चविदारणकुन्दतनो गजमुखसोदरदुर्जय दानव सङ्घविनाशक दिव्यतनो जय जय हे गुहा षण्मुख सुन्दर देहिरतिम् तव पादयुगे प्रतिगिरिसंस्थितभक्तहृदि स्थित पुत्रधनप्रदरम्यतनो भवभयमोचक भाग्यविधायक बुसुतवारसुपूज्य पूज्यतनो। बहुभुज शोभितभन्ध विमोचकबोधफलप्रदबोधतनो जय जय हे गुहाषण्मुख सुन्दर तव पादयुगे शमधनमानितमौनि हृदालय शतमकपालक शङ्कसुवादक दशशतमन्मथ सन्निभसुन्दर कुण्डलमण्डितकर्णविभो जय जय हे गुहषण्मुखसुन्दर देहिरतिं तव पादयुगे गुहतरुणारुणचेलपरिष्कृततारकमारकमारतनो जलनिधितीरसुशोभिवरालय शङ्करसन्नुत विहितमहाध्वर सामनिमन्त्रित सौम्य हृदन्तर सोमतनो जय जय हे सुन्दर देहिरतिम् तव पादयुगे लवलिकया सह केलिकलापरदेवसुतार्पितमाल्यतनो गुरुपदसंस्थितशङ्करदर्शिततत्त्वमय विभो। ವಿಧಿ ಪೂಜಿತ ಬ್ರಹ್ಮಸುತಾರ್ಪಿತ ಭಾಗ್ಯಸುಪೂರಕ ಯೋಗಿತನೂ ಜಯ ಜಯ ಹೇ ಗುಹ ಷಣ್ಣುಖುಂದರ ದೇಹಿರತಿ ತವ ಪಾಯುಗೇ ಕಲಿಜನಪಾಲ ಕಂಜಸು ಲೋಚನ ಕುಕುಟಕೇತನ ಕೇಲಿತನೂ ಕೃತಬಲಿಪಾಲ ಬರ್ಣ ಪಾಹನ ಫಾಲ್ ವಿಲೋಚನ ಶಂಭುತನು शरवणसम्भव शत्रुनिबर्हण चन्द्रसमानन शर्मतनो जय जय हे गुहा षण्मुखसुन्दर देहिरतिम् तव पादयुगे सुखदमनन्तपदान्वितरामसुधीक्षितसत्कविपद्यमिदम् शरवणसम्भव तोषदमिष्टदमिष्ट सुसिद्धिदमार्तिहरम् पठति शृणोति च भक्तियुतो यदि भाग्यसमृद्धिमथो लभते जय जय हे गुह षण्मुखसुन्दर देहिरतिं तव पादयुगे इति श्री अनन्तरामदीक्षितकृत षण्मुखषट् cấm